स्मितमुखी आपीनभक्षोरुहाम् पाणिभ्यां मलिपूर्णरत्नजटकं रक्तोत्तरं बिभ्रतीं सौम्यां रत्नघटस्थरक्तचरणां ध्यायेत् परामम्बिकां ध्यायेत् परामम्बिकाम् रजताचलशृङ्गाग्रमध्यस्थायै नमो नमः हिमाचलमहावंशपावनायै नमो नमः शङ्करार्थाङ्गसौन्दर्यशरीरायै नमो नमः प्रसन्नरकटस्वज्यविग्रहायै नमो नमः महातिशयसौन्दर्यलावण्यायै नमो नमः शशाङ्कशेखरप्राणवल्लभायै नमो नमः सदा पञ्चदशात्मीक्यस्वरूपायै नमो नमः वज्रमाणिक्यकटककिरीटायै नमो नमः कस्तूरीतिलकोल्लासनितिलायै नमो नमः भस्मरेखाङ्कितलसन्मस्तकायै नमो नमः विकचाम्बोरुहदललोचनायै नमो नमः शरज्जाम्बेयपुष्पराजिकायै नमो नमः वसत्काञ्चनताटङ्कायुगलायै नमो नमः तर्पणसङ्काशाकपोलायै नमो नमः ताम्बूलपूरितस्मेरवदनायै नमो नमः सुभद्रदाडिनी बीजरदनायै नमो नमः कम्बभूगसमुच्चाया गन्धरायै नमो नमः पूर्णमुक्तामलोदानासुतारायै नमो नमः गिरीशबद्धमाङ्गल्यमङ्गलायै नमो नमः पद्मपाशां कुशलसत्कराब्जायै नमो नमः पद्मनैरममन्दारसुमालिन्यै नमो नमः सुबन्धयुग्माभसुमुखायै नमो नमः रमणीयतनुर्बाहुसंयुक्तायै नमो नमः कनकाङ्गदकेयूरभूषितायै नमो नमः बृहत्सौवर्णसौन्दर्यवसनायै नमो नमः प्रकम्पितम्बविलसज्जगनायै नमो नमः सौभाग्यजातशृङ्गारमध्यमायै नमो नमः दिव्यभूषणसन्दोहरञ्जितायै नमो नमः पारिजातगुणादिव्यापदाब्जायै नमो नमः सुवर्मरागसङ्काशचरणायै नमो नमः कामकोटिमहापद्मपीठस्थायै नमो नमः श्रीकण्ठनेत्रकुमुदचन्द्रिकायै नमो नमः सदापदमावाणी भीतिकायै नमो नमः भक्तरक्षणदाक्षिण्यकटाक्षायै नमो नमः भूतेशालिङ्गनोद्भूतपुलकाङ्ग्यै नमो नमः अनङ्गजनकापाङ्गवीक्षणायै नमो नमः ब्रह्मोपेन्द्रशिरोरत्नरञ्जितायै नमो नमः शचीमुद्यामरवधुसेवितायै नमो नमः लीलाकल्पितब्रह्माण्डमण्डलायै नमो नमः भूतादिमहाशक्तिसंवृतायै नमो नमः एकादपत्रसाम्राज्यदायिकायै नमो नमः सनकादिसमाराध्यपादुकायै नमो नमः देवर्षिस्तूयमानवैभवायै नमो नमः कलशोद्भवदुर्वासकापूजितायै नमो नमः भक्ते भवत्रषड्वक्त्रवत्सलायै नमो नमः चक्रराजमहायन्त्रमध्यभक्तिन्यै नमो नमः चिदग्निकुण्डसम्भूतसुदेहायै नमो नमः शशाङ्ककाण्डसंयुक्तमुकुटायै नमो नमः पद्महंसवधूमन्दगमनायै नमो नमः वन्दानुजनसन्दोहवन्दितायै नमो नमः अन्तर्मुखाजनानन्दफलदायै नमो नमः पतिव्रताङ्गनाभीष्टफलदायै नमो नमः व्याजकरुणापूरपूरितायै नमो नमः सच्चिदानन्दसंयुक्तायै नमो नमः सहस्रसूर्यसंयुक्तप्रकाशायै नमो नमः रत्नचिन्तामणिगृहमध्यस्थायै नमो नमः आदिवृत्तिगुणादित्यरहितायै नमो नमः महापद्माटवे मध्यनिवासायै नमो नमः जागृत्स्वप्नसुषुप्तीनां साक्षिभूत्यै नमो नमः महापापमुखपापानां विनाशिन्यै नमो नमः दुष्टभीतिमहाभीतिभञ्जनायै नमो नमः समस्तदेवतनुजप्रेरकायै नमो नमः समस्तहृदयाम्बोजदिनजायै नमो नमः अनाहतमहापद्ममन्दिरायै नमो नमः सहस्रारसरोजातवासिकायै नमो नमः उदरावृत्तिरहितपुरस्तायै नमो नमः वाणी गायत्री सावित्री सन्नुतायै नमो नमः रमाभूमिसुताराध्यपदाब्जायै
नमो नमः लोकापुत्रार्जुनश्वेमच्छरणाय नमो नमः सहस्ररति सौन्दर्यशरीराय नमो नमः भावनामात्रसन्तुष्टहृदयाय नमो नमः सत्यसम्पूर्णविज्ञानसिद्धिदाय नमो नमः श्रीलोचनकृतोल्लासफलदाय नमो नमः श्रीसुधाब्धिमणिद्वीपमध्यगाय नमो नमः साक्षात्परविनिर्भेदसाधनाय नमो नमः श्रीनाथासोदरीभूतशोभिताय नमो नमः चन्द्रशेखरपद्मार्तिविभञ्जनाय नमो नमः सर्वोपाधिनिर्मुक्तचैतन्याय नमो नमः नामनारायणाभीष्टफलदाय नमो नमः सृष्टिस्थितिनिरोधानासङ्कल्पाय नमो नमः श्रीषोडशाक्षरी मन्त्रमध्यकाय नमो नमः अनाद्यत्वस्वयंभूः दिव्यमूर्त्यै नमो नमः भक्तहंसपरिमुख्यवियोगाय नमो नमः मातृमण्डलसंयुक्तललिताय नमो नमः खण्डदैत्यमहासत्त्वनाशनाय नमो नमः क्रूरभट्टशिरच्छेदनिपुणाय नमो नमः आनन्द्युतसुराधीशसुखदाय नमो नमः चण्डमुण्डनिशुद्धादिखण्डनाय नमो नमः रक्ताक्षरत्नदिग्वादिशिक्षणाय नमो नमः महिषासुरगौरवीर्यनिग्रहाय नमो नमः प्रकेशमहोत्साहकारणाय नमो नमः महेशयुक्तनटनतत्पराय नमो नमः वरदुर्गाम्बोजचिन्तनाय नमो नमः वृषभध्वजविज्ञानभावनाय नमो नमः जन्ममृत्युजरारोगभञ्जनाय नमो नमः विधेयमुक्तविज्ञानसिद्धिदाय नमो नमः कामक्रोधादिषड्वर्गनाशनाय नमो नमः राजराजार्चितपथसरोजाय नमो नमः सर्ववेदान्तसन्दिग्धसुतत्वाय नमो नमः श्रीवीरभक्तविज्ञानविधानाय नमो नमः अशेषदुष्टतनुजसूदनाय नमो नमः साक्षात् श्रीदक्षिणामूर्ति मनोज्ञाय नमो नमः अयमेधाग्रसम्पूज्य महिमाय नमो नमः दक्षप्रजापतिसुतमेधाढ्याय नमो नमः सुमबाणेक्षुकोदण्डखण्डिताय नमो नमः नित्ययौवनमाङ्गल्यमङ्गलाय नमो नमः महादेवसमायुक्तशरीराय नमो नमः महादेवरतोत्सुक्य महादेव्यै नमो नमः सिन्धूरारुणविग्रहात्तृणजना माणिक्यमौलिस्फुरत्तारानायकशेखरास्मृतमुखी आपीनवक्षोरुहाम् पाणिज्यामणिपूर्णरत्नरजकम् रक्तोत्पलं बिभ्रतीम् सौम्यां रत्नघटस्थरत्नचरणाम् ध्यायेत् पराम्बिका ध्यायेत् पराम्बिका ध्यायेत् पराम्बिका सर्वमङ्गलमाङ्गल्ये शिवे सर्वार्थसाधिके शरण्ये त्र्यम्बके गौरी नारायणे नमोऽस्तुते मुदातकं सदा